इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना उक्तं यत् अद्य विश्वशान्त्यै सम्पूर्णं विश्वं भारतं प्रति पश्यति। तेन भगवतः महावीरस्य जन्मजयन्त्यवसरे 50-उत्तर-पंचविंशतिशततमस्य भगवान् महावीर निर्वाण महोत्सवस्य उद्घाटनं च विहितम्। लोकसभायाः द्वितीयचरणीय निर्वाचनस्य प्रचाराः तीव्रगत्या प्रचलन्ति। द्वितीयचरणाय प्रचाराः बुधवासरे समाप्यन्ते। राष्ट्रीय पात्रता परीक्षायाः यूजीसी नेट इत्यस्य पञ्जीकरणम् आरब्धम्। अन्तिमतिथिः मई मासस्य 10 दिनाङ्कः अस्ति। अमेरिकी प्रतिनिधिसभया यूक्रेन, इस्राएल तथा ताइवान देशानां कृते 95 अर्बुद डॉलर इत्यस्य विधायि देयराशेः सुरक्षा सहायतायाश्च अनुमोदनं कृतम्। अपि च आईपीएल क्रिकेट प्रतिस्पर्धा मालिकायां कोलकाता नाइट राइडर्स दलेन रॉयल चैलेंजर्स बेंगलुरु दलाय 23-200 धावनाङ्कानां लक्ष्यं प्रदत्तम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना अद्य नवदिल्ली नगरस्य भारतमण्डपे भगवतः महावीरस्य जन्मजयन्त्यवसरे 50-उत्तर-पंचविंशतिशततमस्य भगवान् महावीर निर्वाण महोत्सवस्य उद्घाटनं कृतम्। अस्मिन् अवसरे श्री मोदिना स्मारकमुद्रायाः डाकचीटिकायाः च विमोचनं कृतम्। प्रधानमन्त्रिणा उक्तं यत् भारतं न केवलं विश्वस्य प्राचीनतमा जीविता सभ्यता अपितु मानवतायाः आश्रयस्थानमपि अस्ति। सः अवदत् यत् भारतीय चिन्तनं केवलं स्वस्य कृते एव नास्ति अपितु सर्वेषां कृते हितकरं भवति। श्री मोदिना उक्तं यत् अद्य सम्पूर्णं भारतं विश्वे सत्यं तथा अहिंसां च पूर्णविश्वासेन प्रवर्धयति। श्री मोदिना उक्तं अद्यत्वे यत्र विश्वस्य बहवः देशाः महत्त्वम् अधिकं जातमस्ति। विश्वस्य बहवः देशाः संघर्षं कुर्वन्ति, युद्धं च कुर्वन्ति। अस्मिन् समये भारतस्य तीर्थंकराणां शिक्षायाः महत्त्वम् अधिकं जातमस्ति। सः अवदत् यत् अद्य विश्वशान्त्यै सम्पूर्णं विश्वं भारतं प्रति पश्यति। श्री मोदी अवोचत् यत् नूतन भारतस्य अस्याः नूतनायाः भूमिकायाः श्रेयः अस्माकं वर्धमान क्षमतायाः विदेशनीतेः च फलस्वरूपम् अस्ति। अस्मिन् अवसरे केन्द्रीय संस्कृति मंत्री अर्जुन राम मेघवालः अवदत् यत् भगवतः महावीरस्य दर्शनम् अद्यत्वे अपि प्रासंगिकम् अस्ति। अथ जीव जीवनं च देहि इति सिद्धान्तः अद्यत्वे अपि महत्वपूर्णः समयसापेक्षः च अस्ति। तेनोक्तं यत् भगवता महावीरेण अहिंसा, सत्यं, निस्वार्थता, ब्रह्मचर्यं, त्यागः च इत्येतेषां सिद्धान्तं दत्त्वा शान्तिपूर्णं सहजीवनं विश्वभ्रातृत्वं च प्रवर्धितम्। शुक्रवासरे सामान्य निर्वाचनस्य प्रथमचरणीय मतदानस्य सम्पूर्त्यनन्तरमेव अवशिष्टचरणानां निर्वाचन प्रचाराः तीव्राः अभवन्। महागठबन्धन एनडीए आदिसहितानां समस्त राजनैतिक दलानां वरिष्ठनेतारः शीर्ष प्रचारकाश्च मतदातॄन् आकर्षयितुं देशे सर्वत्र बहुविधाः सभाः आयोजयन्ति। द्वितीयचरणीय निर्वाचन प्रचाराणां कृते बुधवासरं यावदेव कालो विद्यते। प्रचाराभियानानां समाप्त्यै 4 दिनानि एव अवशिष्टानि सन्ति। अतः नेतारः सर्वविध प्रयासरताः सन्ति। अस्मिन् चरणे केरलस्य सर्वाणि 20 लोकसभासनेषु, कर्णाटकस्य 28 आसनेषु 14 आसनानां कृते, राजस्थानस्य अवशिष्टेषु 13 आसनेषु, उत्तरप्रदेश महाराष्ट्रयोः 8 आसनेषु, मध्यप्रदेशे 7 आसनानां कृते, असम बिहारयोः 5 आसनेषु, पश्चिमबंग छत्तीसगढयोः 3 आसनेषु, त्रिपुरा जम्मू काश्मीरयोः च एकैकम् आसनस्य कृते मतदानं भविष्यति। विश्वविद्यालय अनुदान आयोगस्य राष्ट्रीय पात्रता परीक्षायाः यूजीसी नेट इत्यस्य पञ्जीकरणं राष्ट्रीय परीक्षण संस्थायाः एनटीए जालपुटे आरब्धम् अस्ति। अवधेयं यत् इयं परीक्षा अस्मिन् वर्षे जून मासस्य 16 दिनाङ्के भविष्यति। पञ्जीकरणं मई मासस्य 10 दिनाङ्कपर्यन्तं कर्तुं शक्यते। शुल्कपूर्तेः अन्तिमा तिथिः मई मासस्य 12 दिनाङ्कः भविष्यति। नेट परीक्षायाम् उत्तीर्णतां प्राप्य कनिष्ठ शोधछात्रवृत्तिं प्राप्तुं शक्यते।
अथ सहायक आचार्य पदे नियुक्त्यर्थं योग्यता च प्राप्यते। छात्राः अस्याः परीक्षायाः आधारेण 63 विषयेषु PhD प्रवेशं प्राप्तुं शक्नुवन्ति। अस्याः परीक्षायाः कृते एकमेव आवेदनपत्रं पूरयितुम् अनुमतिः भविष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषीय तंत्रांशे अपि उपलब्धो भविष्यति। अमेरिकी प्रतिनिधिसभया यूक्रेन, इस्राएल तथा ताइवान देशानां कृते 95 अर्बुद डॉलर इत्यस्य विधायि देयराशेः सुरक्षा सहायतायाश्च अनुमोदनं कृतम्। अस्मिन् आगामि सप्ताहे प्रतिनिधिसभा विधेयकं पारितार्थं स्वीकुर्यात् इति अपेक्षा अस्ति। राष्ट्रपतिः जो बाइडेन देयराशेः प्राप्यमाणमात्रेण हस्ताक्षरं करिष्यामि इति प्रतिज्ञां कृतवान्। विधेयकानुसारं यूक्रेन देशे द्वन्द्वस्य निवारणाय 60.84 अर्बुद डॉलर राशिः प्रदत्तः भविष्यति, यत्र अमेरिकी शस्त्राणि संग्रहणं सुविधाः च पुनः पूरयितुं 23 अर्बुद डॉलर राशिः प्रदत्तः भविष्यति। इस्राएलस्य कृते 26 अर्बुद डॉलर राशिः तथा गाजा देशस्य मानवीय सहायार्थं 9.1 अर्बुद डॉलर राशिः तथा ताइवान सहितस्य भारत प्रशांत क्षेत्रस्य कृते 8.12 अर्बुद डॉलर रूप्यकाणि प्रदत्तानि भविष्यन्ति। राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया उपराष्ट्रपतिना जगदीप धनकडेन प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना च अद्य भगवतः महावीरस्य जयन्त्यवसरे देशवासिभ्यः शुभकामनाः प्रदत्ताः। राष्ट्रपतिना स्वसन्देशे नागरिकेभ्यः आग्रहः कृतः यत् ते भगवतः महावीरस्य शिक्षाम् अनुसृत्य सर्वेषां जीवानां हिताय कार्यं कर्तुं प्रतिज्ञां कुर्युः। सा प्रोक्तवती यत् भगवतः महावीरस्य संयम, नैतिकता, अहिंसा, अधारणा उपदेशाः अद्यत्वे अपि प्रासंगिकाः सन्ति। उपराष्ट्रपतिः जगदीप धनकड़ः अवदत् यत् भगवान् महावीरः अस्मान् शान्तियुतस्य, सौहार्दपूर्णस्य, समृद्धस्य च समाजस्य निर्माणाय मार्गं प्रदर्शितवान्। धनकड़ महोदयः नागरिकान् भगवतः महावीरस्य आदर्शानां प्रति प्रतिबद्धतां प्रदर्शितुम् आग्रहं कृतवान्। प्रधानमन्त्रिणा उक्तं यत् शान्ति, संयम, सद्भावनया सम्बद्धाः भगवतः महावीरस्य सन्देशाः विकसित भारतस्य निर्माणे देशस्य कृते प्रेरणास्पदाः सन्ति। अद्य नवदिल्ल्याः कांग्रेस मुख्यालये कांग्रेस केन्द्रीय निर्वाचन समित्याः लोकसभा निर्वाचन सम्बद्ध उपवेशनम् अभवत्। उपवेशने दलाध्यक्षः मल्लिकार्जुन खर्गे, कांग्रेस संसदीय दलाध्यक्षया सोनिया गान्धिना सह अन्येपि वरिष्ठ नेतारः उपस्थिताः आसन्। पंजाब राज्यस्य वरिष्ठाः दलनेतारः अपि सभायाम् उपस्थिताः आसन्। IPL क्रिकेट प्रतिस्पर्धा मालिकायां कोलकातायाः ईडन गार्डन्स इत्यत्र कोलकाता नाइट राइडर्स अथ रॉयल चैलेंजर्स बेंगलुरु इत्यनयोः दलयोः मध्ये प्रतिद्वन्द्वं प्रचलति। कोलकाता नाइट राइडर्स दलेन रॉयल चैलेंजर्स बेंगलुरु दलाय 23-200 धावनाङ्कानां लक्ष्यं दत्तम्। पूर्वं रॉयल चैलेंजर्स बेंगलुरु दलेन पणकं विजित्य क्षेत्ररक्षणं कृतं। कोलकाता नाइट राइडर्स दलेन 20 क्षेपचक्रेषु 6 क्रीडकहानौ 22-200 धावनाङ्काः समार्जिताः। अन्यत्र चण्डीगढस्य मल्लनपुर स्थितस्य महाराजा यादवीन्द्र सिंह अन्ताराष्ट्रिय क्रिकेट क्रीडाङ्गणे सायं 7:30 पंजाब किंग्स अथ गुजरात टाइटन्स दलयोः मध्ये प्रतिद्वन्द्वं भविष्यति। पुनः मुख्यवार्ताः एकवारम्। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना उक्तं यत् अद्य विश्वशान्त्यै सम्पूर्णं विश्वं भारतं प्रति पश्यति। लोकसभायाः द्वितीयचरणीय निर्वाचनस्य प्रचाराः तीव्रगत्या प्रचलन्ति। द्वितीयचरणाय प्रचाराः बुधवासरे समाप्यन्ते। राष्ट्रिय पात्रता परीक्षायाः UGC नेट इत्यस्य पञ्जीकरणम् आरब्धम्। अन्तिमा तिथिः मई मासस्य 10 दिनाङ्कः अस्ति। अमेरिकी प्रतिनिधिसभया यूक्रेन, इस्राएल तथा ताइवान देशानां कृते 95 अर्बुद डॉलर इत्यस्य विधायि देयराशेः सुरक्षा सहायताश्च अनुमोदनं कृतम् इति वार्ताः।